ओम गं गणपते नमः। ओम प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छंद नंदा शक्ति रक्त दंतिका बीजम अग्निस्तत्वं ऋग्वेद स्वरूपम श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः ध्यानम्। ओम खड्गम चक्र गदेषु चाप परिघांशूलं भूषण्डीं शिरशंखं संदयतीं कैस्तीं नयनां सर्वांगभूषावृतां नीलास्मृतिमास्य पाददशकां सेवी महाकालिकां यामासुसपितो हरो कमल्यो हन्तु मधुं कैटभम्। ओम नमः चंडिकाय। ओम ऐं मार्कंडेय उवाच। ओम सावर्णी सूर्यतनयो मनु कथयति अष्टमा निशामय तदुत्पत्तिं विस्तराद गदतु मम महामायानुभावेन यथा मन्वन्तराधिप स बभूव महाभागा सावर्णिस्तनयो रवि स्वरोचिषि अंतरे पूर्वं चैत्यवंश समुद्भव सुरथो नाम राजा भूत समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्रा निवौरसान् बभूत् शत्रवो भूपा कोला विन्ध्वंसी नस्तदा तस्य तैरभवद युद्धमति प्रबलदण्डिन न्यूनरपि स तैर्युद्धे कोला विन्ध्वंसी वीर्यतः तथा स्वपुरमायातो निजदेशाधिपो अभवत् आक्रान्तः स महाभागस्तस्तदा प्रबलारिभिः अमात्यर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृग्या व्याजेन हत्ता स्वाम्य स भूपति एकाकी हयमारुह्रा जगाम गहनं वनं सत्तत्राश्रम मद्राच्छिद द्विजवर्यस्य मेधस प्रशान्त स्वापदाकीर्णं मुनिशिष्योपशोभितम् तस्थो कश्चित् कालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सो अचिन्तयत् तदा तत्र ममत्वाकृष्टचेतना मत्पूर्वे पालितं पूर्वं मया हीनं पुरं हि तथा मद्भृत्यस्तैर्सद्वृत्तधर्मतः न पाल्यते न वा न जाने स प्रधानो मे सुरहस्ति सदा मदा मम वैरी वशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसाद धन भोजने अनुवृत्तिं ध्रुवं ते अद्य कुर्वन्त्यन्यमहीवृताम् असम्यक् व्ययशीलस्य कुर्वती सततं वयं सञ्चितात्मसु अतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सतं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासो वैश्यमेकं ददर्श स पृष्ठस्तेन कस्त्वं भो हेतुश्चागमने अत्र कः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपते प्रयोदितं प्रत्युवाच स तं वैश्य प्रशयावनतो नृपं वैश्युवाच समार्धिर्नाम वैश्यो अहमुत्पन्नो दैन्यां कुले पुत्रदारे निरस्तश्च धनलोभाद साध्वी विहीनश्च धनैर्दारे पुत्रेरादाय मे धनं वनमभ्यागतो दुःखी निरश्चाप्त बन्धुभिः सो अहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृता दुर्वृता किं नु मे सुता। राजोवाच यन्निरस्तो भवान् लुब्धे पुत्रदारादिभिर्धने तेषु किं भवतः स्नेहमनुबध्नाति मानसम्। वैश्वाच एमेतदर्था प्राह भवानस्मद्गतं वचः किं करोमि नो बध्नाति मम निष्ठुरतां मनः यः संत्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दि तेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत् प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्मतेष्वप्रीतिषु निष्ठुरं। मार्कण्डेय उवाच ततस्तो सहितो विप्रं तं मुनिं समुपस्थितो समाधिर्नाम वैश्यो असो स च पार्थिव सत्तमः कृत्वा तो यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथा कश्चिच्चक्रतुर्वैश्य पार्थिवो
राजउवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व ततः दुःखाय यन्मे मनसा स्वचित्ताय ततां विना ममत्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतो यथाज्ञस्य किमेतन्मुनिसत्तमः अयं च निकृता पुत्रेर्दारैर्भित्तेस्तथोञ्जितः स्वजनेन च सन्त्यक्तेषु हार्दि तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितो दृष्टदोषे अपि विषये ममत्वाकृष्टमानसो तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि ममास्य च भावत्येषा विवेकान्धस्य मूढता श्रीवाज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरे विषयस्य महाभाग याति चैवं पृथक् पृथक् दिवाना प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रो प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किं नु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यतथोभयो ज्ञानी अपि सति पश्येतान् पतङ्गाञ्छावचञ्चुषु कर्मोक्षात्रीतान् महत्पीडयामानानपि क्षुधा मानुषा मनुजव्याघ्रसा विलासा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिता महामाया प्रभावेण संसार स्थिति कारिणा तन्नात्र विस्मयः कार्यो योग निद्रा जगत्पते महामाया हरश्चैष तया सम्मोहाते जगत ज्ञानिनामपि चेतांश देवी होती ही सा बलादाकृष्यत् मोहाय महामाया पृच्छति तया विसृज्यते विश्वं जगदेतचराचरम् सहसा प्रसन्ना वरदा नृणां भवति मुक्तेन सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्ध हेतुश्च सैव सर्वेश्वरी राजवाच भगवन् काहि सा देवी महामायति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्माविदाम्बर ईश्वरवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुजगत्ते कारणवीकृते आस्तिर्य शेषं भजत्कल्पान्ते भगवान् प्रभु तदा द्वावसरो घोर विख्यातं मधुकेटभो विष्णुकर्णमलद्भूतो हन्तुं ब्रह्माण्डमुद्धतो स नाभिकमले विष्णु स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसरो चोग्रो प्रसूतं च जनार्दनं तुष्टाव योगनिद्रां तामेकाग्रहृदये स्थितः विबोधनार्थाय हरे हरे नेत्र कीर्तालयां विश्वेश्वरीं जगदात्रीं श्री सिंहारकारिणीं विद्यां भगवतीं विष्णुतुलां देश प्रभुत् ब्राह्मोवाच त्वं स्वाहा त्वं सदा त्वमेव सत्कारा सुरात्मिका सदा त्वमक्षरे नित्ये मात्रात्मिका स्त्या अर्धमात्रा स्त्या नित्या अनुचार्या विशेषतः तुम्हें संध्या सावित्रीं तम देवी जननी परा धारते विश्वं तत् सृज्यते जगत तत्पालयते देवी त्वमशन्ते च सर्वदा विशिष्टो सृष्टिरूपा त्वं स्त्रीरूपा च पालयतः संगृहीतरूपान्ते जगतः जगन्मयी महाविद्या महामाया महामेधा महास्मृति महामोहा च भवती महादेवी महाश्री प्रकृतिस्थं च सर्वसुगुणते विभावनी कालरात्रि महारात्रि होमरात्रि सदानुद्यम शिष्यमीश्वरी त्वमीश्वर बुद्धिर्बुद्धिलक्षणा लज्जा पुष्टिस्था तुष्टिष्ठं शांति शांतिरेव च खंगनी शूलिंग घोरा गदनी चक्रिणी तथा शंखनी चापनी बाणवृष्णी परिगाविधा सौम्या सौमित्रा शेष समय भ्यस सुंदरी परा परिणाम परमा त्वं प्रेमेश्री यच किंचित कदस्तु सद सद्वा खिलात्मके श्रेयस या शक्ति सा त्वं किं स्ते स्ते त्या या त्वया यशष्टा जयत् प्राप्यति योत सोऽपि निद्रावशं नितकस्तं स्तोति महेश्वर विष्णु शरीरगामीशान एव च कारितास्ति तस्तं कहर्तुं शक्तिमान् भवेत् सात्मित्वं प्रभावेश्वर देवी संस्थं यतो दुरादर्श असुरं मत्कर्टघोरबुद्धं जय स्वामी नित्यम् अच्युतो लघुबुद्धस्य केतमस्य अन्तिमेतो महासुरो श्रीवाच एवंस्ता तदा देवी तामसी तत्र वेदसा विष्णु प्रबोधनार्थाय निहन्तुं मधुकैटभो
नेत्रस्य नासिका बाहु हृदयभ्यस्तथोरस निर्गम्य दर्शने तस्थो ब्रह्माणो व्यक्त जन्मन उत्तस्थो च जगन्नाथस्तया मुक्तो जनार्दन एकर्णवे अहिशयनात् ततः सदृशे च तो मधुकैटभो दुरात्मानावति वीर पराक्रमो क्रोध रक्ते छाड़ावत्तुम ब्रह्मांडं जनितोदमो समुत्थाय ततस्ताभ्यां युधे भगवान् हरि पंचवर्ष सहस्राणि बाहु प्रहरणो विभु तवाप्यति बलन्मतो महामाया विमोहितो उक्तवन्तो वरो अस्मतो व्रियतामिति केशवम् श्री भगवानुवाच भवेता मद्दद मे तुष्टो मम वध्याव भावपि किमन्येन वरेणात् एतावद्धि घृतं वरं मम ऋषिर्वाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्य ताभ्यां गदितो भगवान् कमलेक्षण आवां जहि न यत्वर्वी शरीरेण परिप्लुता ऋषिर्वाच तथेत्युक्त्वा भगवता शंख चक्र गदावृता कृत्वा चक्रेण वै छिन्ने जघने शिरसि तयो एवमेष समुत्पन्ना ब्रह्माणा सन्निष्ठा स्वयं प्रभावमस्य देव्यास्तु भूय शृणु वदामि ते ओम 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 ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा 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 ओम यस्य उत्तर चरित्रस्य रुद्रसी महासरस्वती देवता अनुष्टुप छंद हिमा शक्ति विरामरी बीजम सूर्यस्तत्वं ऋग्वेद स्वरूपम महासरस्वती प्रीत्यर्थे उत्तर चरित्र पाठे विनियोगः ओम घंटासुर हरानि शंख मुसले चक्रम धनुषायकम हस्ता जयतिम घनांतिबिल सहितानुतिलप्रभाम गौरी देश समुद्भवम तियदा आधार भूतम महापुरामत सरस्वती मुनि वये शुंभावेदाद्रिम ओम क्लीं ऋषिर्वाच ओम पुरा शुंभ निशुंभाभ्याम असुराभ्याम सजीपते त्रैलोक्यम यज्ञ भागस्य हर्ता मदबलाश्रयात् तावेव सूर्यतं तद्वदधिकारं तथेन्दवं कवीरमथ याम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्वहनिकर्म च ततो देवाविर्धूता भ्रष्टराज्य पराजिता हिताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृता महासुराभ्यां तां देवीं संस्मरन्त्य पराजितां तयास्माकं वरो दत्तोत् यथा आपत्सुत् स्मृताखिला भगवता नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवात् हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुं मायां प्रतुष्टुः देवावचु ओम नमो दिव्ये महादिव्ये शिवाय सत्यम नमो नमो प्रकृति भद्राय नेता प्रदा समतम रौद्राय नमो नित्याय गौराय धात्याय नमो नमो ज्योत्स्नाय चंद्रूपणे सुखाय सत्यम नमः कल्याणे प्रणतम वृद्धे सिद्धे कुर्मो नमो नमः नैरति भूतम लक्ष्मी सर्वाणे ते नमो नमः दुर्गाय दुर्गपाराय साराय सर्वकारिणे ख्याते ते कृष्णाय धूम्राय सत्यम नमः अतिसौम्याति रुद्राय नतास्तस्यै नमो नमः नमो जगत प्रतिष्ठाय दिव्य कृत्ये नमो नमः या देवी सर्वभूतेषु विष्णुमाय सविता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु यत्नेते वेदीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मुद्रारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु युधारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु देवारूपेण संस्था
नमस्तस्यै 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 नमो नमः यादे सर्वभूतसुतुष्रूपेण संस्था नमस्तस्यै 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 नमो नमः यादे सर्वभूतसुमातृरूपेण संस्था नमस्तस्यै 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 नमो नमः यादे सर्वभूतसु भ्रांतिरूपेण संस्था नमस्तस्यै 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 नमो नमः इंद्राणी मधिष्ठात्री भूतानां चाक्रियोषि आहूत्य सत्यम तस्य व्याप्ति दिव्यो नमो नमः चित्ररूपेण केस्तनमेत दिव्यापे स्थिता जगत् नमस्तस्यै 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 नमो नमः स्त्रे पूर्वं भीष्ट संशयातः सुरेन्द्रेण ते शिवता करोतु साना शुभेतृषु शुभानि भद्राणि भेन्तु जापदा या साम्प्रतं पिते रश्मा वृषा च शरणमश्यते या च स्मिता क्षणमेव हन्तिनः सर्वा पुतो भक्तिमुनिमूर्तिभिः श्रीवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यायोत् तोयेत् जाहन्वया नृपनन्दनात् सब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिः स्तूयते अत्र कात्न शरीरकोशातश्चास्याः समुद्भूता ब्रवीच्छिवा स्तोत्रं ममेतत् क्रियते शुम्भदैत्य निराकृते देवे समेते समरे निशुम्भेन पराजिते शरीरकोशात् तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूत सापि पार्वती कालिकेति समाख्याता हिमाचल कृताश्रया ततो अंबिका परम रूपं विभ्राणां सुमनोहरं ददर्श चण्डो मुण्डस्य भृत्यो शुम्भनुशुम्भयो ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा कप्यास्ते स्त्री महाराज भासयन्ति हिमाचलं नैव तादृक क्वचित् रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काव्यसो देवी गृहातां चासुरेश्वर स्त्रीरत्नमती चार्वङ्गी धोदयन्ती दिशस्पीशा सा तु तिष्ठति दैत्येन्द्रतां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजास्वादिनी वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावत समानीतो गजरत्नं पुरन्दरात् पारिजात तरुश्चायं तथैवोच्चैस्रवाहय विमानं हंस संयुक्तमेततिष्ठति ते अङ्गणे रत्नभूतमिहानीतं यदा सिद्वेधसो अद्भुतं निधरेश महापद्मं समानीतो धनेश्वरात् किञ्जल किनिं ददो चाब्धिर्मालान् पंकजां छत्रं ते वारुणं गेहे काञ्चन स्रावे तिष्ठति तथायं स्यन्दरो यः पुरा आसीत् प्रजापते मृत्युरुत्क्रान्तिदा नाम शक्तिरीशा त्वया हर्ता पाशसलिलराज्यस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिचाताश्च समस्ता रत्नजातयः वह्निरपि ददोत् तुभ्यमग्निशौचे च वाससि इवं दैत्येन रत्नानि समस्तान्यहृतानि ते श्रीरत्नमेषा कल्याणी त्वया कस्मान् गृह्राते श्रीवाच निशम्येत वाचः शुम्भ स ददा चण्डमुण्डयो प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्यं सा गत्वा वचनान् मम यथा चाभ्यति सम्प्रीत्य तथा कार्यं त्वया रघु स तत्र गत्वा यत्रास्ते शैलोद्देशे अतिशोभने सा देवी तां ततः प्राह सलक्षणं मधुरया गिरा दूतवाच देवी दैत्येश्वर शुम्भ त्रैलोक्ये परमेश्वर दूतो अहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञा सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारीश यदा शृणुष्व तत मम त्रैलोक्यमखिलं मम देवावसानुगा यज्ञभागानहं सर्वानुपासनामि पृथक् पृथक् त्रैलोक्ये वरत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हत्वा देवेन्द्रवाहनं क्षीरोदमथनोद्भूतमस्वरत्नं ममामरे उच्चे स्रव संसज्ञं तत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु गेषु च रत्नभूतानि भूतानि तानि मेव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरुविक्रमं
भयत्वं चञ्चलापाङ्गी रत्नभूता शिवयत परमेश्वर मतुलं प्राप्स्यसे मत्परिग्रहात् एतद् उद्धयात् समालोच्य मत्परिग्रहतां व्रज। ईश्वरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगो दुर्गा भगवती भद्रा येदं धार्यते जगत्। देवी उवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् योजितं। त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं। त्रेतामल्पबुद्धित्वात् प्रतिज्ञा या कृतात्म पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलोत् लोके स मे भर्ता भविष्यति। तदा गच्छतु शुम्भो अत्र शुम्भो वा महासुर मां जित्वा किं चिरीणात्र पाणिं गृह्णातु मे लघु। दूतवाच अवलिप्तासि मैवं त्वं देवी ब्रूहि ममाकृता त्रैलोक्ये किं पुमास्तिष्ठेदग्रे मनुष्यं अन्येषामपि दैत्यानां सर्वे देवा न वै विधुः तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्रीत्वमेकिकात्। इंद्राधा सकला देव्यास्तुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रिव्याससि सम्मुखं। सा त्वं गच्छ मय वक्ता पार्श्वं शुम्भनिशुम्भयो केशाकर्षण निर्धुत गौरवास्मा गमिष्यसि। देवुवाच एवमेतद् बलि शुम्भो निशुम्भश्चाति वीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा। स त्वं गच्छ मयुक्तं तेन यदेतत्सर्वमादृतः। तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत्। ॐ ऐं ह्रीं क्लीं चामुण्डायै स्वाहा। ओं नागाधीश्वर विष्टरां बड़ी बड़ोन्तु सुररत्नावली भास्वदेहलतां दिवाकर निभां नेत्रदोष भास्यां मालव कुंभ कपाल नीरजकरां चंद्रा चूड़ां परां सर्वगेश्वर भरवांक निलयां पद्मावतीं चिंते। श्रीवाच इत्याकर्ण वचो दिव्या स दूतो अमर्षपूरितं समाचष्ट समागम्य दैत्य राजाय विस्तराद। तस्य दूतस्य तद्वाक्यमाकर्ण्यासुराट् ततः सक्रोध प्राह दैत्यानामधीपं धूम्रलोचनम्। हे धूम्रलोचनासु त्वं स्वसैन्यपरिवारितः तामानय बलाद दुष्टं केशाकर्षणविवलं तत्परित्राणदः कश्चिदतिष्ठते अपरत्न स हन्तव्यो अमरो वापि यच्छो गन्धर्व एव वा। श्रीवाच तेनाज्ञप्तस्ततः शीघ्रं स दत्तो धूम्रलोचनावृतः षष्ठया सहस्राणां सुराणां द्रुतं हयो। स दृष्ट्वा तां ततो देवीं तुहिनाचल सनिस्तं जगादोच्चे प्रयाहेति मूलं शुम्भनिशुम्भयो न चेत्प्रीत्याद भवति मत्भर्तारमुपैष्यति। ततो बलान्यामेष केशाकर्षणविवलां। देवी उवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्यसीत् मामेवं ततः किं ते करोम्यहम्। ईश्वरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचना हुङ्कारेणैव तं भस्म सा चकाराम्बिका। ततः कथं क्रुद्धं महासैन्यं सुराणां तथाम्बिका वर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधेत्। ततो धूतशठः क्रोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो दिव्या स्ववाहनः कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्राम्य चाधरिणान्यान् च जघान महासुरान् केषांश्चित् पाटयामास नखे कोष्ठानि केसरी। तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहुशीर्षः कृतास्तेन। तथा परे पपो च रुधिरं कोष्ठादन्येषां धृतकेसर क्षीण तद्बलं सर्वं क्षयं नीतं महात्मना। तेन केसरिणा दिव्या वाहने नाति कोऽपि न श्रुत्वा तमसुरं दिव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी केसरिणा। ततः चुकोप दैत्याधिपति शुम्भः प्रस्फुरिताधर
आज्ञापयामास च तो चण्डमुण्डो महासुरो हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितो तत्र गच्छत गत्वा च सा समानीयतां लघु येषे स्वाकृस्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधे सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् ओम ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा ओम ध्यायं रत्नपीठे चुक्कलपठितं श्रीमतीं श्यामलाङ्गीं नयस्त्रीकाङ्गीं सरोजे सकलधरां वल्लकीं वादयन्तीं कल्लारा बद्धमालां निमित्तविलसचोलिकां रक्तवस्त्रं मातङ्गीं शङ्खपात्रं मधुमधुनां चोत्कोदिभाशिबालाम् ओम श्रीवाच ओम आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्ड पुरोगमः चतुरङ्गबालोपेतायुरभ्युदतायुधः दद्रिसुस्ते ततो देवी मिषद्दासां व्यवसितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तं समादातुमुद्दामं चक्रुरुद्धतात्न आकृष्टचापाशिधरास्तथान्ये तत्समीपगा ततः कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनं मषीवर्णं भूतदा भ्रुकुटिकुटिला तस्या ललाटफलकातृतं कालीकरालवदना विनिष्क्रान्ताशिपासिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपी चर्म परिधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्न रक्तनयना नादा पूरितदिङ्मुखा सा वेगेनाभिपतितात् घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत् तद्बलम् पार्ष्णिग्राहाङ्कुशग्राहियोध घण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगे रथं सारथिना सह निक्षिप्य वक्त्रे दर्शनैश्चर्वयन्त्यतिभैरवम् एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चवान्यामूरसान्यामपोथयत तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथाश्रे मुखेन जग्राह रुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वं सुराणां दुरात्मनां ममर्दाभच्छ यच्चान्यानन्याश्च ताडयत्तथा असिना नेता केचित् खट्वाङ्गताडिता जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा छडेन तद्बलं सर्वं सुराणां निपातितं दृष्ट्वा चण्डो अभिदुद्रावतां कालीमतिभीषणां सर्ववर्षैर्महाभीमैर्भीमाक्षीं तां महासुरा छादयामास चक्रस्य मुण्डक्षिप्ते सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभूर्यथार्कबिम्बानि स बहूनि घनोदरं ततो जहासातिरुषा भीमं भैरवनादिनी काली करालवक्त्रान्तर्दुर्दशनोज्ज्वला उत्थाय च महासिं हम देवी चण्डं धावत धृत्वा चास्य केशेषु शिरस्तेनासीना छिन्नत अथ मुण्डो अभ्यधावत्तां दृष्ट्वा चण्डं निपातितं तमप्यापातयद्भूमौ सा चण्डिका विहतं रुषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च महावीर्यं दिशोऽस्मि भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रम् अभ्येत्य चण्डिकां मया तवात्रोपहरितो चण्डमुण्डो महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि श्रीवत् तवानीतो ततो द्रष्टाव चण्डमुण्डो महासुरो उवाच कालीं कल्याणी ललितं चण्डिका उवाच यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागतः चामुण्डेति ततो लोके ख्याता देवी भविष्यति ओम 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 ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा
ओम अरुणाम करुणातरंगिताचिं धिस्पाशांकुश्चापवाण हस्ताम अणमादिभिरावितं मयूखेर अमिते विभावे भवानी। ओम ऋषिर्वाच चंडे च नियते दैत्ये मुंडे च विनिपातिते बहुलेषु च सन्न्येषु चैतेषु श्रीश्वर ततः कोप पराधीन चेता शुंभ प्रतापवान उद्योगम सर्वसैन्यानां दैत्यानामादिदेशः अध सर्वबलर्दैत्या खडशीतिरुदायुधा कंबुनां चतुरशीति निर्यान्तु स्वबलर्वृता कोटिवीर्याणि पंचाशत् सुराणां कुलानि वै शतं कुलानि धम्राणां निर्गच्छन्तु ममाज्ञया कालका दोहृदा मौर्या कालकेयास्तथासुरा युद्धाय सज्जा निर्यान्तु आज्ञा त्वरिता मम इत्याज्ञाप्यासुरपति शुम्भो भैरव शासन निर्जगां महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्याश्वने पुरयामास धरणी गगनान्तरं ततः सिंहो महानादमतीव कृतवान् नृपः घण्टाश्वनेन तन्नादमम्बिका चोपबृंहयत धनुर्जा सिंह घण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणे काली जिज्ञेत्निविस्तारिताननात् तं निनादमुपसृत्य दैत्य सैन्यश्चतुर्दिशं देवी सिंहस्तथा काली सरोषे परिवारितः एतस्मिन्नन्तरे भूपय विनाशाय सुरद्विषं भवायामर सिंहानामतिवीर्यबलान्वितः ब्रह्मोषगुः विष्णुनां तथेन्द्रस्य च शक्त्यः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् युद्धुमायो हंसयुक्तविमानाग्रे साच्च सूत्रकमण्डलो आयाता ब्रह्माण शक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी विषारूढ़ा त्रिशूलवरधारिणी महाही वलया प्राप्ता चंद्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहनात् योद्धुमभ्यायो दैत्यानम्बिका गोरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि सन्निहिता शंख चक्र गदा सांग्र खड्ग हस्ताभ्युपायो यज्ञवारामतुलं रूपं या बिभ्रतो हरे शक्ति साप्यायो तत्र वाराहिं बिभ्रति तनु नरसिंहिं सिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सट्टा क्षेप क्षिप्त नक्षत्र संहति वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्र नयना यथा शक्रस्तथैव सा ततः परवृत्तस्ता वीशानो देवशक्तिभिः अन्यन्तामसुरा शीघ्रं मम प्रीत्या चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्र शिवा सत्निनादनी साच्चाह धूम्रजटिलमीशानमपराजिता दूत त्वं गच्छ भगवन् पार्श्वं शुम्भ निशुम्भयो ब्रूहि शुम्भं निशुम्भं च दानवावती गर्वितो ये चान्ये दानवास्तत्र युद्धाय समुपस्थिता त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुज यूयं प्रयात पातालं यदि जीवितुमिच्छत बलाबले पादथ चेद्भवन्तो युद्धकाङ्क्षिणा तदा गच्छत तृप्यन्तुमच्छिवा पेशितेन वः यतो नियुक्तो दैत्येन तया दिव्या शिवा स्वयं शिवदूतीति लोके अस्मिंस्ततः साख्यातिमागता ते अपि श्रुत्वा वचो दिव्या सर्वाख्यातं महासुरा अमर्षा पूरिता जग्मुर्यत्र कात्यानि स्थिता ततः प्रथममेवाग्रे सरशक्तिष्टिवृष्टिभिः वशुरुद्धतामस्तां देवीं मरार्यः सा च तान् प्रहितान् वाणञ्चूलशक्तिपरस्वधान् चिच्छेद लीलयात्मात् धनुर्मुक्तेर्महेशभिः तस्याग्रतस्तथा कालीशूलपातविदारितान् कटवाङ्गपोथितांश्चारिन् कुर्वती व्यचरत् तदा कमण्डलु जलाक्षेपहत वीर्यान् हतोजसः ब्रह्माणि चाकरोच्चतृण येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वेष्टैः दैत्या जङ्घान् कौमारी तथा शक्त्यातिकोपना इन्द्री कुलिशपातेन शतशो दैत्यदानवात् पेतुर्विदारिता पृथिव्यां रुधिरोगप्रवर्षिणः
तुंड प्रहार विध्वस्तात दृष्टा गच्छत वक्षस वाराह मूर्त्या न्यपतंश्चक्रेण च विदारितः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजो नादा पूर्णदिगम्बरा चाट्टहासैरसुरात्न शिवदूत्य विदूषितः पेतु पृथिव्यां पतितांस्ताश्च खादाथ सा तदात्म इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्टवाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् युद्धमभ्यायो क्रुद्धो रक्तबीजो महासुरान् रक्तबिन्दुर्यदा भूमौ पतस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युधेज्ञ स गदां पाणिरिन्द्रियशक्त्या महासुरः ततश्चन्द्री स्ववज्रेण रक्तबीजमताडयत कुलिशेनाहतस्याशु बहुशुश्रावशोणितं समुत्तस्तुस्ततो योधास्तद्रुपास्तत्पराक्रमः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्विवीर्यबलविक्रमः ते चापि युधुस्तत्र पुरुषा रक्तसंभवा समं मातृभिरत्युग्रशस्त्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणा भेजघान गदया ताडयामास इन्द्रितमसुरेश्वरं वैष्णवी चक्र भिन्नस्य रुधिरस्राव संभवे शास्त्र जगद्व्याप्तं तत्प्रमाणैर्महासुरे शक्त्या जघान कौमारी वाराहि च तथासिना आश्रितेन रक्तबीजं महासुरं स चापि गदया दैत्य सर्वा एवा हनत पृथक् मातृकोप समाविष्टो रक्तबीजो महासुर तस्य हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपात यो वै रक्तो घस्तेन संक्षत सो असुरा तस्यासुराश्रिक्सम्भूतैरसुरे सकलं जगत् व्याप्तमासीत्तो देवा भयमाजग्मुरुत्तमं तान् विष्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीच्छ त्वं वक्त्रीडानेन गिरिगिना वशयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्य क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चुग्रो न त्वत्पश्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघान तम मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो असावाजघानाथ गदया तत्र चण्डिकां न चास्य वेदनां चक्रे गदा पातो अल्पिकामपि तस्य हतस्य वेदेहात्तुत् बहुशुश्राव शोणितं यतस्तस्तद्वक्त्रेण चामुण्डा सम्प्रीतेच्छति मुखेन समुद्गतात् ते अस्य रक्तपातान् महासुरात् तांश्च खादाथ चामुण्डा पपोतस्य च शोणितं देवी शूलेन वज्रेण बाणैरशिभिरिष्टिभिः जघान रक्तबीजं तं चामुण्डा पितशोणितं स पपात महीपृष्ठे शस्त्रसंघसमाहतः निरक्तस्य महीपालरक्तबीजो महासुर ततस्ते हर्ष मतुलमवापु स्त्रीदशा नृप तेषां मातृगुणो जातो ननर्ता शृङ्गमदोद्धतः ॐ ॐ ॐ ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा ॐ ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा ॐ बन्धुक काञ्चन विभं रुचिराक्षमालं पाशङ्कुशो च वरदां निजवा उदण्डे विभ्राण इन्दु शकलाभरणं त्रिनेत्रं वरदां विच्चे मनीषं वपुराश्रयामि श्रीवाच ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमात्मयं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः
ईश्वरवाद चकार कोपमतुलं रक्ते बीजे निपातिते शुंभासुरो निशुंभस्य हते स्वन्येषु चाहवे अन्यमानम् आस्त्यन्यं विलोक्य वर्षमुद्वहन् अभ्यधावन्नि शुंभो अथ मुख्यया सुरसेनया तस्याग्रतस्तथात्न पृष्ठे पार्श्वयोश्यत्न महासुरा संदष्टोष्ठपुटा क्रुद्धा हन्तुं देवीमुपाययो आजगां महावीर्यं शुंभो अपि विश्वबलवृतात्न निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतिवासिदेव्यात्न सुमनुशुंभयो सर्वर्षमतियोग्रं मोघयोरिव वर्षतो चिच्छेदास्ताञ्चरास्ताभ्यां चण्डिका स्वसरोत्करे ताडयामास चाङ्गेषु सहस्रौघैरसुरेश्वरो निशुम्भोन्नेषितं खड्गं चर्मवचादाय सुप्रभम् अताडयन्मूर्धनित सिंहं दिव्या वाहनमुत्तमं तडिते वाहने देवी क्षुरप्रीडाशीमुत्तमं निशुम्भस्यासु चिच्छेदत्न चर्म चाप्यष्टचन्द्रिकं चिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसो असुर तामप्यस्य द्विधा चक्रे चक्रीडाभिमुखागतां कुपाद्मातो निशुम्भो अथ शूलं जग्रादानवम् आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्यात् गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या शूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातरतीव संक्रुद्ध प्रययौ हन्तुमम्बिकां स रथस्थस्तचित्थात्युच्चैर्गृहीत परमायुधे भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खं वादयत ज्या शब्दं चापि धनुषश्चकारातीव दुस्सहं पूरयामास कुकुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोविधायिना ततः सिंहो महानादैस्तया जिते महामदे पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं क्षमामताडयत कराभ्यां तन्निनादेन प्रक्ष्वनास्ते तिरोहिता अट्टहास शिवं शिवदूती चकारः ते शब्दैरसुरास्त्रेषु शुम्भकोपं परं ययो दुरात्मस्तिष्ठतिष्ठेति व्याजहाराम्बिकात् यथा यदा तदा जयत्यभिहितं देवैराकाशसंस्थिते शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालाभीषणा आयान्ति वह्निकूटाभासा निरस्तस्या महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घात निस्वनोत् घोरोचितवानवनिपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेद स्वशरैरुग्रे सतसो अथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजिघानत् तं स तदा व्यतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुक आजघान सरदेवीं कालीं केसरीणं तथा पुनश्च कृत्वा बाहुनामयुतं धनुजेश्वरः चक्रायुधेन दितिजच्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गति नाशिनी चिच्छेद तान् चक्राणि स्वसरे सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत् वै हन्तुं दैत्यसेना समावृतः तस्यापतत् एवासु गदां चिच्छेद चण्डिका खङ्गेन स्थितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भं मरार्दनं हृदि विव्याध शूलेन वेगा विध्यन चण्डिका
भिन्नस्य तस्य शूलेन हृदयानि श्रितो अपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन तस्य निष्कामतो देवी प्रहस्य स्वनवत्ततः शिरश्छेद खंगिन ततो असावपतद्भुवि ततः सिंहश्च खादोग्रं दृष्टा क्षुण शिरोधारान् असुरांस्तथा काली शिवदूती तथा परान् कौमारी शक्ति निर्भिन्नात् केचिन्ने सूर्महासुरा ब्रह्माणी मंत्रभूतेन तो ये नान्ये निराकृता महर्षि त्रिशूलेन भिन्ना पेतुस्तथा परे वाराहे तुण्डघातेन केचिरुणे कृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवा कृता वज्रेण चन्द्री हस्ताग्रमुक्तेन तथा परे केचिद्विने सुरा केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपे ओम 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 ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा ओम उत्पत्ति हेम रुचिरां रविचन्द्रवहनी नेत्रां धनुस्तरयुक्ताङ्कुशपाशूलं रमरभुजधरतीं शिवशक्तिरूपां कामश्रीं हृदीं भजामि धृतेन्दुलेखां ओम ऋषिवाच ओम निसिंहं नेतं दृष्ट्वा भ्रातरं प्राणसंवितम् अन्यमानं बलं चैव शुम्भ क्रुद्धो अब्रवीद्वच बलाबले पादुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी। देवुवाच एकैवाहं जगत् यत्र द्वितीयात्मिका ममापरा पश्चेता दुष्टमेव विशन्त्यो मद्विभूतया ततः समस्तास्तात् देव्योत् ब्रह्माणि प्रमुखालयं तस्य देव्यास्तनो जग्मुरे कैवासितदाम्बिका। देवुवाच अहं विभूत्या बहुभिरीह रूपैर्यदा स्थितः तत्संहृतं मयैकैव तिष्ठाम्याजो स्थिरो भव स्थिर्वा ततः प्रवृत्ते युद्धं दिव्या शुम्भस्य चोभयो पश्यतां सर्वदेवानां सुराणां च दारुणं सर्वर्षे सिते सहस्रेस्तथास्त्रैश्चैव दारुणे तयोर्युद्धं भूय सर्वलोकभयङ्करं दिव्यान्यस्त्राणि सदसो मुचे अन्यथाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्ज लीले उग्रहुङ्कारोच्चारणादिभिः ततः सदर्देवीमाच्छादयत सो असुरः सापि तत्कुपिता देवी धनुश्चिच्छेद चेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथाददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानुमत अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः तस्या पतत एवासु खड्गं चिच्छेद चण्डिका धनुर्मुक्ते श्रितैर्बाणैश्चर्म चार्ककरामलं हताश्व स तदा दैत्यश्छिन्न धन्वा विसारथि जग्राहमुद्गरं घोरमम्बिका निधनुद्धत चिच्छेदापततस्तस्य मुद्गरं निशिते सरे तथापि सो अभ्यधावत्तं मुष्टिमुदम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गव देव्यास्तं चापि सा देवी तिले नूरस्य ताडयत तलप्रहाराभेतो निपपात महितले स दैत्यराजा सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृहोच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युधे तेन चण्डिका नियुधं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतु प्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं शुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेप धरणीतले स क्षिप्ते धरणीं प्राप्य मुष्टिमुद्धम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि स गत्तासु पपातोर्व्यां देवी शूलाग्रविच्छत चालयन सकलां पृथिवीं साब्धिद्वीपां सपर्वतं ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि
जगत्स्वास्थमतिवाप निर्बलं चावन्नभ उत्पात मेघा शुल्कात् ये प्रागा संस्थे समं ययुः सरितो मार्ग वहिन्यस्तथा संस्तत्र पातिते ततो देवगणा सर्वे हर्ष निर्भर मानसा बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगु आवादयंस्तथैवान्ये ननतुश्चाप्सरो गणा बभूव पुण्यास्तथा वाता सुप्रभो अभो दिवाकरः चज्ज्वलुश्चाग्नयः शान्ता दिग्गजनितस्वनः ओम ओम ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा ओम बालर्वेति मुंद किरीटां तुंगकिचां नयनत्रयुक्तां स्मेरक्षिं वरदाङ्कुशपाशा भीति करां प्रभजे भुवनेशीं ओम ऋषिर्वाच ओम देव्या हते तत्र महासुरेन्द्रे सेन्द्रासुरा वाहिनी पुरोगमास्तां कात्यायनीं तुष्टु उरिष्टलाभाद विकासी वक्त्राब्ज विकासिताशा देवी प्रपन्नार्ति हरि प्रसिद्ध प्रसिद्ध मातर जगत अखिलस्य प्रसिद्ध विश्वेश्री पाहि विश्वं त्वमिश्री देवी चराचरस्य आधारभूता जगत्स्वमेका महिस्वरूपेण यतः स्थितासि अपां स्वरूप स्थितया त्वयेतदाप्यायते कीर्तनमलङ्गवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि विमाया समोहितं देवी समस्तमेतद् त्वं वै प्रसन्ना भुवि मुक्ति हेतु विद्या समस्तास्तव देवी वेदा स्त्रियः समस्ता सकला जगत्सु त्वैकया पूरित मम्मे तत्काते स्तवी स्तव्य परा प्रोक्ति सर्वभूता यदा देवी स्वर्ग मुक्ति प्रदायिनी त्वं स्तुता स्तेका वा भवन्तु परमुक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि सन्निहिते स्वर्गापवर्गते देवी नारायणी नमस्ते कला काष्ठादि रूपेण परिणाम प्रदायिनी विश्वस्यो परतो शक्ति नारायणी नमस्ते सर्वमंगलमंगल्ये शिवे सर्वासाधिके शरणत्रंबिके गौरी नारायणी नमस्ते सृष्टि स्थिति विनाशानां शक्तिभूते सनातनी गुणाश्रय गुणमय नारायणी नमस्ते शरणागत दीनार्थ परित्राण प्राणे सर्वस्यार्थे देवी नारायणी नमस्ते हंसयुक्त विमानस्ते ब्रह्माणी रूप धारणी गौशाम्बचरिके देवी नारायणी नमस्ते त्रिशूल चंद्राहिधरे महाविषुव वाणी मासी स्वरूपिण नारायणी नमस्ते मयूर कुक्कुट वृते महाशक्तिरे धरे अनघे कौमारी रूप संस्थाने नारायणी नमस्ते शंख चक्र गदा सांगर गृहित परमायुधे प्रसिद्ध वैष्णवी रूपे नारायणी नमस्ते गृहितोग्र महाचक्रे दृष्टो धृत वसुंधरे वाराह रूपिणी शिवे नारायणी नमस्ते नृसिंह रूपेण उग्रेण हंतुम दैत्यान कृतो धमे त्रैलोक्य त्राण सहिते नारायणी नमस्ते किरीटिनी महावज्रे सहस्त्र नयनोज्वले वृत प्राण हरे चंद्रे नारायणी नमस्ते शिवदूती स्वरूपिण हत दैत्य महाबले घोर रूपे महारावे नारायणी नमस्ते दृष्टा कराल वदने शिरो माला विभूषणी चामुंडे मुंडमथने नारायणी नमस्ते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टि स्वदे ध्रुवे महारात्रि महाविद्ये नारायणी नमस्ते मेधे सरस्वती वरे भूति ब्रवी तामसी नियते त्वं प्रसीदेशे नारायणी नमस्ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्यस्रायि नो देवी दुर्गे देवी नमस्ते तत्ते वज्रं सम्यं लोचनत्रयभूषितं पातु न सर्वभीतिभ्य कात्यायनी नमस्ते ज्वाला कराल मत्युग्रम शेषासुरशूद्रं त्रिशूलं पातु नो भीतिर्भद्रकाली नमस्ते इनस्तेयांशे सेनापुरे या जगता सा घंटा पातु नो देवी पाभ्यो अनसुतानिव असुरा श्री शापंकचर्चितस्ते करोज्ज्वला शुभाय खड्गो हुवतु चंडिके त्वां नता वयं रोगान् शेषन पंचतुष्टादि कामान् सकलान् विष्टान् त्वामस्तानां नाराणां त्वामसृता हस्तरतां प्रयान्ति एतत् कृतम् एतत् कदनं त्वया धर्मद्वेषां देवी महासुराणां रूपैरनेकैर्बहुधा आत्ममूर्तिं कृत्वा विके तत्प्रकरोति कन्या विद्यासु शास्त्रेषु विवेकदीपे स्वाध्येषु वाक्येषु च का त्वदन्या ममत्वगर्ते अतिमहान्धकारे विभ्रामयत्येतदतीव विश्वं रक्षांसि यत्रोग्र विशास्य नागा यत्रारोदस्सु बलानि यत्र दावानो यत्र धाब्धिमध्ये तत्र स्थितात् त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्दा
भवति भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्रा देवी प्रसीद परिपालय नो अरिभीते नित्यं यथासुरवधादधुर्नैव श्रद्धा पापानि सर्वजगतां समं नयासु उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीद देवीं प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनां मीडे लोकानां वरदा वः देवी उवाच वरदाहं सुरगणवरं यन्मनसेच्छथ तं ऊर्ध्वं प्रेच्छामि जगत्तामुपकारकं देवावचु सर्वा बाधा प्रशमनं त्रैलोक्यस्य क्लेश्वरी एमे त्वया कार्यमस्मद्वैर्विनाशनं देवी उवाच वैवस्वते अंतरे प्राप्ते अष्टाविंशतिमेतने युगे शुम्भो निशुम्भश्चैवान्योत्पत्स्येति महासुरो नंद गोपगृहे जाता यशोदा गर्भसंभवा ततस्तो नाशयिष्यामि विंध्याचल निवासिनी पुनरप्यतिरौद्रेण रूपेण पृथ्वीतले अवतीर्यत्न हनिष्यामि वैप्रचित्तास्तु दानवान् भक्षयन्त्यास्य तानुग्रान् वैप्रचित्तान् महासुरान् रक्ता दन्ता भविष्यन्ति दाढीमिकुसुमोपमा ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सत्यं रक्तदन्तिकां भूयश्च शतवार्षिक्यां मनंभसि मुनिभिः संस्तुता भूमो संभविष्याम्ययो निजा तथा सत्येन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजा शताक्षीमिति मां ततः ततो अहमखिलं लोकमात्मदेह समुद्भवे भरिष्यामि सुरा शाकैरावृष्टे प्राणधारके शाकमृति विख्यानि तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामित्यमुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा रूढाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्ये यशटपदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरं भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा वातेऽहं करिष्यामि हरिसंशयम् ओम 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 ऐं ह्रीं क्लीं चामुण्डाय स्वाहा ओम विद्युदांशं प्रभां ऋक्पति स्कंदे स्त्यां विष्णां कन्याभिः करवाल खेट विलसदस्ताभिराशयुतं हस्ते चक्र गदा खेट विष्का शापं गुणं तर्जनीं विभ्रां मण्डलातिं सहिद्रां दुर्गां त्रिनेत्रां भजे ओम देवी उवाच ओम एभिस्त्वश्च मां नित्यं स्तोष्यते यः समाहिता तस्याहं सकलां बाधां नाशयिष्याम्यसंशयम् मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयो अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम महात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापद भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुतोत् न भयं तस्य दस्युतोत् वा न राजतः न शस्त्रान्नलतो योगात् कदाचित् भविष्यति तस्मान्ममेतान् महात्म्यं पठितव्यं समाहिते श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तदा उपसर्गान् शेषांस्तु महामारी समुद्भुवान् तथा त्रिविधमुत्पातं महात्म्यं समयेन्मम यत्रे तत्पठयते सम्यङ्गनित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायामग्निकार्ये महोत्सवे
सर्वं ममेतच्चरितमुच्चार्यं श्राव्यमेव च जानता अजानता वापि बलिपूजां तथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूज्या क्रियते या च वार्षिकी तस्य ममेतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा विनुर्मुक्तो धन धान्य श्रुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशय श्रुत्वा ममेतन्माहात्म्यं तथा चोत्पत्त्या शुभा पराक्रमं च युद्धेषु जायते निर्भय पुमान् रिपवा संशयं यान्ति कल्याणं चोपपद्यते नंदते च कुलं पुंसां महात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चुग्रासु महात्म्यं शृणुयान्मम उपसर्गाशमं यान्ति ग्रहपीडास्य दारुणा दुःस्वप्नं च निर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकम् संघातभेदेन च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तानामशेषेणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेव नाशनं सर्वं ममेतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपश्च गन्धदीपैस्तथोत्तमे विप्राणां भोजनैर्होमै प्रोक्षणीयैर्हर्निशम् अन्यस्य विविधैर्भोगै प्रदानैर्वत्सरेण या प्रीतिर्मेत्न क्रियते सास्मिन् सकृत्सु चरिते श्रुते श्रुतं हरति पापानि तथा आरोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम उद्देशु चरितं यन्मे दुष्टदैत्यनिवारणं तस्मिन् श्रुते वैरीकृतं भयं पूषां न जायते युष्माभिस्तुतयोत्न याश्च ब्रह्मार्षिभिः कृता ब्रह्माणा च कृतास्तास्तुत्न प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्नि परिवारितात्न दस्युभिर्वायुवृतः शून्ये गीतो वापि शत्रुभिः सिंहव्याघ्रानुयातोत्न वा वने वा वनहस्तिभिः राजा राज्ञा क्रुद्धेन त्याज्ञप्तो वध्यो बन्धगतो अपि वा आघूर्णितोत्न वा वातेन स्थिता पोते महार्णवे पतत्सुत्न चापि शास्त्रेषु संग्रामे बहृष दारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्दितो अपि वा स्मरन् ममेतच्चरितं नरो मुच्येत संकटात् मम प्रभावात् सिंहादादस्योत्न वर्णस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्येतामेव देवानां तत्रैवान्तरधीयत ते अपि देवा निरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागभुजा सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्यात्मनेते शुम्भे देवरीपो युधि जगद्विध्वंसिनी तस्मिन् महोग्रे अतुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनं ते तन्मोहराते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा रिद्धिं प्रयच्छति व्याप्तं ते तत् सकलं ब्रह्माण्डं मनुजेश्वर महाकाले महामारी स्वरूपया शैवकाले महामारी शैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां शैवकाले सनातनी भवकाले नृणां शैव लक्ष्मीर्विधि प्रदा गृहे सेवा भावे तथा लक्ष्मीर्विनाशायोपजायते। पुष्पा संपूजिता पुष्पैर्धूप गन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मी गतिं शुभाम् ॐ ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा ॐ बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशभरा भीतिर्धारयन्तीं शिवां भजे। ॐ श्रीवाच ॐ एतत्ते कथितं भूप देवी महात्म्यमुत्तमम् एवं प्रभावा सा देवी येदं धार्यते जगतः विद्या तथैव क्रियते भगवद्विष्णुमाया
तया त्वमेष वैश्यस्य तथैवान्ये विवेकिनः मोहरान्ति मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भोग स्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिपः प्राणिपत्य महाभागं तमृषिं संसितव्रतं निर्वीणो अतिममत्वेन राज्यापहरणेन च जगाम सदस्तपसे च स वैश्यो महामुने सन्दर्शनार्थमुम्बाया नरीपुलिन सन्निस्था स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपनं तो तस्मिन् पुलिने देव्या कृत्वा मूर्तिं महिमयीम् अर्हणं चक्रतुस्तस्यात् पुष्पधूपाग्नितर्पणे निराहारो यथाहारो तन्मनस्को समाहितो ददतुस्तो बलिं चैव निजगात्रा श्रीगुच्छितम् इवं समाराधयतो स्त्रीभिर्वर्षयतात्मनो परितुष्टा जगद्धात्री प्रत्यक्षं प्राचण्डिका। देवी उवाच यत् प्रार्थयते त्वया भूप त्वया च कुलनन्दन मतस्तत्प्राप्यतां सर्वं परितुष्टा ददामि ततः। मार्कण्डेय उवाच ततो बव्रे नृपो राज्यं बिभ्रंशयन् जन्मनि अत्रैव च निजं राज्यं हत शत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं बव्रे निर्वीणमानस ममैत्यहमिति प्राज्ञसङ्गविमुच्यति कारकम्। देवुवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यति भवान् हत्वा रिपुनः स्खलितं तव तत्र भविष्यति मृतश्च भूय सम्प्राप्य जन्म देवादिवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति। वैश्यवर्य त्वया यस्य वरो अस्मत्तु अभिवाञ्छितः तं प्रयच्छामि संसिद्धेत् तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बहुवान्तरहितात् शब्दो भक्त्या ताभ्यामभीष्टुता। एवं देव्या वरं लब्धा सुरथा क्षत्रियर्षभः सूर्याजन्म समासाद्ध सावर्णिर्भविता मनुः। एवं देव्या वरं लब्धा सुरथा क्षत्रियर्षभः सूर्याजन्म समासाद्ध सावर्णिर्भविता मनुः। क्लीं ओम ओम ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा ओम ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा अपरासहस्राणि केन्द्रशम्यादाशिनति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जाने विसर्जनं पूजां च नयामि क्षम्यतां परमेश्वरी। मंत्रहीनं क्रियाहीनं भक्तिहीनं श्रेयश्री यत्पूजितां मयि पूर्णं तदस्मै अपराशतं कृत्वा जगदम्बेति चोचरेत् यां गतिं समाप्नोति न तं ब्रह्माद्यसरा सापराधस्मि शरणं प्राप्तास्तं जगदम्बिके। इदानीमनुकम्पे मेते चाकुर्व ज्ञानदेशस्तेन भान्तेन कृतं तत्सर्वं क्षम्यतां देवी परमेश्वरी। कामेश्वरी जैनमाता विग्रहे ग्रहणचारिमां विद्या परमेश्वरी गृहातिगृहा गोप्ते ग्रहणाश्रम कृतं जपं सति भवति मे देवी तत्प्रसाद श्रेयश्री। ओम ओम ऐं ह्रीं क्लीं चामुण्डा विच्चे स्वाहा।